ॐ मूलाधारे वार्जपत्रे सुचतुष्के वं शं शं सं वर्णविशाले सुविशाले रक्तं वर्णं श्रीगणनाथं भगवन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। स्वादिष्टाने षड्जडपत्रे सतुलिगे बालान्तावाद्वर्णविशाले सुविशाले पीतं वर्णं वाक्पतिरूपं गृह्णन्तं नाभौ पद्मौ पत्रदसारे डफवर्णे लक्ष्मीकान्तं गरुडारूढं नरवीरं नीलं वर्णं निर्गुणरूपं निगमान्तं हृत्पाद्मान्ते द्वादशपत्रे कटवर्णे साम्बं शैवं हंसविशेषं समयन्तं सर्गस्तन्यं कुर्वन्तं शिवशक्तिं कण्ठस्थाने चक्रविशुद्धे कमलान्ते चन्द्राकारे षोडशपत्रे स्वरवर्णे मायाधीशं बीजं शिवन्तं निजरूपम् आज्ञाचक्रे भृक्तिस्थाने द्विदलान्ते हंसं बीजं ज्ञानसमुद्रं गुरुमूर्तिं विद्युद्वर्णं ज्ञानमयन्तं जटिलाख्यं मूर्धिस्थाने वार्जपत्रे शशिबीजे शुभ्रं वर्णं पद्मशास्त्रं सुविशालं हंबीजाख्यं वर्णशास्त्रं तुर्यान्तं ब्रह्मानन्दं ब्रह्ममुकुन्दं भगवन्तं ब्रह्मज्ञानं सत्यमनन्तं भवरूपं पूर्णं चिद्गणपद्यमखण्डं शिवरूपं शान्ताकारं शेषशयानं सुरवन्द्यं कान्तानादं कोमलगात्रं कमलाक्षं चिन्तारत्नं चिद्गणपूर्णं द्विजराजं मूलाधारे वार्जपत्रे सुचतुष्के वं शं शं सं वर्णविशाले सुविशाले रक्तं वर्णं श्रीगणनाथं भगवन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీ పతంజలియే నమః. ఈరోజు పారాయణం పూర్తి.